कृष्ण यत्र पार्थो तत्रः तत्र श्रीदयो भूतद्रवाणी धर्मधर्मः स्मरे सकल कल्याणं वाजनं यत्र जायते पुरुषस्वजनं नित्यं भजामि शरणं हरे सर्वदा सर्वकार्येषु नासित्वे सायमङ्गलम् तेषां हृदयस्थो भगवान् मङ्गलाय तनो हरे लाभस्तेषां व्यक्तेषां कुलस्तेषां पराभवः तेषाम् इन्द्रियहृदयस्थानो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूस्याः हस्तं प्रक्षाल्य अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमद्ब्रह्माण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमुदलानदीर्णस्य श्रीभूसमेत श्रीवेङ्कटेश्वरस्वामिनः सत्कृपया श्रीमद्वेदनाथप्रतिष्ठापनाचार्य वेदान्तप्रवर्तकाचार्याः श्रीमत्परमहंसपरिव्राजकाचार्य श्री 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 श्रीमन्नारायण रामानुजय स्वामी मंगलाशासन पूर्वकं शुभाभ्यां शुभे मंगले मुहूर्ते अत्र प्रज्ञा जम्बोद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीगंगा कावेर्यो मध्यदेशे समस्त देवता भगवद्भागवत आचार्य संविदौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवाद 6 संवत्सराणां मध्ये स्वस्ति श्री विश्वावसुनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाख मासे कृष्णपक्षे अद्यां षष्ठ्यां शुभऋतौ शुभवासरे उत्तरा फाल्गुन नक्षत्रे शुभवासरे शुभ नक्षत्रे इंद्रवास सौम्य अद्याः इंद्रवासरे शुभवासरे शुभ नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां अस्यां शुभऋतौ अस्य जमानस्याः गोत्रोद्भवस्य गोत्रोद्भवस्य नामधेयस्य विजयसार नामधेयस्य धर्मपत्नी निर्मला नाम्न्याः पुत्रस्य वेंकट उदय सिमन नामधेयस्य धर्मपत्नी वैष्णवी नाम्न्याः साई पनिसिमन नामधेयस्य सहकुटुंबानां అందరూ కూడా మీ గోత్రాలు చెప్పుకోండి ఆ సిద్ధమానస్యాహ గోత్రోద్భవస్య అలాగే ఇంట్లో మీకన్నా పెద్దవాళ్ళు ఉంటే